शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापद्यानि स्वनेन च प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी प्राच्यां रक्ष प्रतीच्यां चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तै भुवम् सोमयानि यानि रूपानि त्रयिलोके ते यानि चात्यंत घोरानि तैरक्षास्मम स्थाभुवम् खड्गशूलगदादीनि यानि चास्त्रानि तें विके करपल्लवसंगीनि तैरस्मान् रक्षसर्वतः खड्गशूलगदादीनि यानि चास्त्रानि तें करपल्लवसङ्गीनितैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतांधात्री तथा गन्धानुलेपनैः ऋषिरुवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतान् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता प्राहप्रसादसु समस्तान् प्रणतान् सुरान् भक्त्या समस्ते स्त्रीदशायिर दिवेर धूपेर सुदु पिताम प्राह प्रसाद सुमुखी समस्तान प्रणतान सुरान देवी वचा वृतांत्रीदशास सर्वे यदस्मतो भीवान्छितम् ददाम्यामति प्रीत्या स्तवे रे भिसुपुजिता प्रियतान्त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् ददाम्यहमतिप्रीत्या स्तवैरेभिः सुपूजिता देवा ऊचुः भगवत्या कृतम् सर्वं न किञ्चिदवशिष्यते यदयन्निहतः महिषासुरः देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदेयस्त्वयास्माकं महेश्वरि संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यदि चापि वरोदे यस्त्वयास्माकं महेश्वरि संस्पृदा संस्पृदा त्वन्नो हिम्से था परमापदह येष्च मर्त्यस्तवैरे भिस्त्वाम स्तोष्यत्य मलानने तस्य वित्तरधर विभवैर धनादारादी तस्य वित्त तरдир विभवैर धनदारादि संपदां वृद्धये स्मत् प्रसन्नत्वं भवेता सर्वदां अम्बिके वृद्धये स्मत् प्रसन्नत्वं भवेता सर्वदां अम्बिके इति प्रसादिता देवैर् जगतोर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली भभुवांतर हितां रूपा रुषिरुवाच इति प्रसादिता देवर जगतोर्थे तथा तमना भद्रकाली भभुवांतर हितां रूपा इत्ये तत्कति तम्भुपा संभुता पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितम्भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहासा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः पुनश्च गौरी देहासा समुद्भूता यथा वधाय दुष्टदैत्यानाम् तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानाम् देवानामुपकारिणी तच्छृणुष्वमयाख्यातै यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तशृनुष्व मया ख्यातै यथावत् कथयामि ते ह्रीं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये इन्द्रादिस्तुतिर्नाम चतुर्थोऽध्यायः